अथ नवमोऽध्यायः। ब्रह्मोवाच ज्ञातोऽसि मेध्यसुचिरान् ननु देहभाजाम् न ज्ञायते भगवतो गतिरित्यवद्यम् नान्यत्वदस्ति भगवन् अपि तन्न शुद्धम् मायागुणव्यतिकरात् यदुरुर्विभासि रूपं यदेतद् अवबोधरसोदयेन सश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतम् अवतारशतैकबीजम् यन्नाभिपद्मभवनात् अहमाविरासम् नातः परम् परमयद्भवतः स्वरूपम् आनन्दमात्रम् अविकल्पम् अविद्धवर्चः पश्यामि विश्वसृजम् एकमविश्वमात्मन् भूतेन्द्रियात्मकम् अधस्तवुपाश्रितोऽस्मि तद्वागिदम् भुवनमङ्गलमङ्गलाय ध्याने स्मनोदर्शितम् तवुपासकानाम् तस्मै नमो भगवते अनुविधेम तुभ्यम् यो नादृतो नरकभाग्भिः असत्प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धम् जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम् भक्त्या गृहीतचरणः परया च तेषाम् नापैशिनाथ हृदयाम्बुरुहात् स्वपुंसाम् तावद्भयम् द्रविणगेह सुहृन्निमित्तम् शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेदि असदवग्रहार्तिमूलम् यावन्न तेऽङ्घ्रिमभयम् प्रवृणीतलोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनात् विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवाय दीना लोभाभिभूतमनसो अकुशलानि शश्वत् क्षुत्तृधातुभिरिमा मुहुरर्द्यमानाः शीतोष्णवातवर्षैः इतरेतराच्च कामाग्निनाच्युत रुषा च सुदुर्भरेण सम्पश्यतो मनवुरुक्रमसीदते मे यावत् पृथक्त्वम् इदमात्मन इन्द्रियार्थ मायाबलम् भगवतो जनईश पश्येत् तावन्न संसृतिरसौ प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहम् वहति क्रियार्ता अन्यापृतार्थकरणा निशिनिश्चयाना नानामनोरथधिया क्षणभग्ननिद्राः दैवाहतार्थरचना ऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वम् भावयोगपरिभावितहृत्सरोज आस्ते श्रुतेक्षितपथो ननु नाथ पुंसाम् यद्यद्धियात बुरुगाय विभावयन्ति तत्तद्वपुः प्रणयसे सदनुग्रहाय नातिप्रसीदति तथोपचितोपचारैः आराधितः सुरगणैः हृदि बद्धकामैः यत्सर्वभूतदयया सदलभ्ययैको नानाजनेष्ववहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरद्वराद्यैः दानेन चोग्रतपसा व्रतचर्यया च आराधनम् भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितः करिचित् ध्रियतेन यत्र शश्वत्स्वरूपमहसैव निपीतभेद मोहाय
बोधदिषणाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीलारासाय ते नमः चक्रमेश्वराय यस्यावतारगुणकर्म विडम्बनानि नामानि ये सुविगमे विवशा गृह्णन्ति तेनैकजन्मशमलम् सहसैव हित्वा संयान्त्यपावृतमृतम् तमजम् प्रपद्ये यो वाहं च गिरिशश्च विभुस्वयं च स्थित्युद्भवप्रलयहेतव आत्ममूलम् भित्त्वा त्रिपाद्ववृधयेकगुरुप्ररोहः तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशाम् सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै यस्माद्बिभेम्यहमपि द्विपरार्धधिष्ण्यम् अध्यासितः सकललोकनमस्कृतम् यत् तेऽपे तपो बहुसवो अवरुरुत्समानः तस्मै नमो भगवते अधिमकाय तुभ्यम् तिर्यङ् मनुष्य विबुधादिषु जीवयोनिषु आत्मेच्छयात्मकृतसेतु परीप्सयायः रेमे निरस्तरतिरप्यवरुद्धदेहः तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः अन्तर्जले हि कशिपुस्पर्शानुकूलाम् भीमोर्मिमादिनि जनस्य सुखं विवृण्वन् यन्नाभिपद्मभवनाद् अहमासमीड्या लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थ भवाय योग निद्रावसानविकसन्नडिने क्षणाय सोऽयं समस्तजगतां सुहृदेकात्मा सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मे दृशम् अनुस्पृशताद्यथाहम् स्रक्ष्यामि पूर्ववदिदं प्रणतप्रियोऽसौ येष प्रपन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतारः तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतो युञ्जीत कर्मशमलं च यथा विजह्याम् नाभिह्रदादिह सतोऽम्भसि यस्य पुंसो विज्ञानशक्तिरहमासम् अनन्तशक्तेः रूपं विचित्रमिदमस्य विवृण्वतो मे मारीरिशिष्टनिगमस्य गिरां विसर्गः सोऽसौ अदभ्रकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादम् माध्यागिरापनयतात् पुरुषः पुराणः मैत्रेय उवाच स्वसम्भवं निशाम्यैवं तपोविद्यासमाधिभिः यावन्मनोवचस्तुत्वा विररामस खिन्नवत् अताभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यतिकराम्भसा लोकसंस्थानविज्ञान आत्मनः परिकिध्यतः तमाहाघादयावाच कश्मलं शमयन्निव श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यमम् आवह तन्मयापादितं ह्यग्रे यन्मां प्रार्थयते भवान् भूयस्त्वं तपातिष्ठ
विद्यां चैव मदाश्रयां ताभ्याम् अन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान् ततात्मनि लोके च भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन् मयि लोकां स्वमात्मनः यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रतिचक्षीत मां लोको जह्यात् तर्ह्येव कश्मलम् यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वाराज्यमृच्छति नानाकर्मवितानेन प्रजा बह्वीः सुसृक्षतः नात्मावसीदति अस्मिंस्ते वर्षीयान्मदनुग्रहः ऋषिम् आद्यं न बध्नाति पापीयां स्वां रजोगुणः यन्मनो मयि निर्बद्धं प्रजाः संसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्सायाम् आत्मा मे दर्शितो बहिः नालेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कर्ताङ्गमत्स्तोत्रं मत्कथाभ्युदयाङ्कितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रं ते लोकानां विजयेच्छया यदस्तौषीः गुणमयं निर्गुणं मानुवर्णयन् य एतेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैः दानैर्योगसमाधिना प्रार्थं निःश्रेयसं पुंसां मत्प्रीतिः तत्त्वविन्मतम् अहम् आत्मात्मनां धातः प्रेष्टः सन् प्रेयसामपि अतो मयि रतिं कुर्यात् देहादिः यत्कृते प्रियः सर्ववेदमयेनेदम् आत्मनात्मात्मयोनिना प्रजासृजयथा पूर्वं याश्च मय्यनुशेरते मैत्रेय उवाच तस्मा एवं जगत्स्रष्ट्रे प्रधानपुरुषेश्वरः व्यज्येदं स्वेन रूपेण कञ्जनाभस्तिरो दधे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।